पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्। पद्मरागमणिप्रख्यां हेमताटङ्कभूषितां रक्तवस्त्रधरां देवीं रक्तमाल्यानुलेपनाम् अञ्जनाञ्चितनेत्रान्तां पद्मपत्रनिभेक्षणां नित्यक्लिन्नां नमस्यामि चतुर्भुजविराजिताम्।